अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्। गुणत्रयम्। प्रीति अप्रीतिविषादात्मकाः प्रकाशप्रवृत्तिनियमार्थाः अन्योन्याभिभवाश्रयजननमिथुनवृत्तयश्च गुणाः इति सांख्यकारिका। गुणाः प्रीति अप्रीतिविषादात्मकाः प्रकाशप्रवृत्तिनियमार्थाः अन्योन्या अभिभवाश्रयजननमिथुनवृत्तयश्च भवन्ति इति अन्वयः। सत्त्वं रजः तमः इति एते त्रयः गुणाः सन्ति। प्रीत्यात्मकः सत्त्वगुणः, अप्रीत्यात्मको भवति रजोगुणः, विषादात्मको भवति तमोगुणः इति। सत्त्वगुणः प्रकाशे समर्थः, रजोगुणः प्रवृत्तिसमर्थः तथा च तमोगुणः नियमनसमर्थः अस्ति। पुनश्च इमे गुणाः परस्परम् अभिभूय तिष्ठन्ति, परस्परं जननहेतुकाः सन्ति, परस्परम् आश्रित्य तिष्ठन्ति इति। अतः इमे गुणाः प्रीति अप्रीतिविषादात्मकाः प्रकाशप्रवृत्तिनियमादिषु समर्थाः, परस्परम् अभिभूय आश्रित्य समर्थाः युक्ता भवन्ति। यथा काचित् सुन्दरी सुशीला च स्त्री पत्युः कृते सुखकारणं भवति, तस्याः सपत्नीनां कृते दुःखकारणं भवति। सा एव पुनः कामातुरस्य पुरुषस्य कृते मोहकारणं भवति इति। सत्त्वगुणः रजस्तमसोः वृत्तिं जनयति, एवमेव रजोगुणः अपि सत्त्वतमसोः वृत्तिं जनयति। यथा कश्चित् सुशासकः दयाशीलः न्यायवान् राजा सदा प्रजापालने तत्परो भवति, सः प्रजानां सुखकारणं भवति। दुष्टान् दण्डयति नाशयति वा तदा सः राजा दुष्टानां दुःखकारणं भवति। दीनान् प्रति दयां प्रदर्श्य मोहकारणं च भवति। तमोगुणोऽपि सत्त्वरजसोः वृत्तिं जनयति। यथा मेघाः स्वयम् आवृताः सन्ति अन्येषां सुखं जनयन्ति। वृष्टिद्वारा ते एव मेघाः कृषकान् कृषिकार्ये प्रवर्तयन्ति, पुनश्च विरहीनां नारीणां कृते मोहं जनयति इति भावः। एतत् चित्रं विभीषणस्य अस्ति। एषः सत्त्वगुणस्य प्रतीकः, अतः सात्विकः। इदं चित्रं रावणस्य अस्ति। रावणः रजोगुणस्य प्रतीकः, अभिमानी क्रियाशीलता एतस्य स्वभावः। इदं चित्रं कुम्भकर्णस्य। अत्र कुम्भकर्णः तमोगुणस्य प्रतीकः, आलस्य निद्रातन्त्रादिकं तमोगुणस्य स्वभावः।